మనం ఇది పట్టుకో. రండి రామ్మా, నువ్వు ముందురా. हरि ओम तत्संजोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिघातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे ओम शान्ति शान्ति शान्तिः सहस्रशीरुषा भूमिं विश्वतो ऋत्वा अत्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यश्च भव्यम् उतामृतस्व शेषानः यदन्नेनातिरोहते एतावानस्य महिमा अधोऽध्याय गुश्च पूरुषः पादोश विश्वभूतानि त्रिपादश्च अमृतं दिवि त्रिपादोद्बोधयत् पुरुषः पादोशेह भवात् पुनः अनेन महाकाली महासरस्वती महालक्ष्मी देवता पूजां समर्पयामि। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ओम शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वामेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि शान्ति शान्ति शान्तिः आनंदकर्पूर नीराजनम् ओम कल्याणाद्भुत गात्राय कामितार्थप्रदायिने श्रीमद्वेंकटनादाय श्रीनिवासाय मंगलम् लक्ष्मी सविभ्रमालोक शुभ्रो विभ्रम चक्षुषे चक्षुषे सर्वलोकानां वेंकटेशाय मंगलम्।